प्रज्ञाविवर्धन कार्तिकेयस्तोत्र योगीश्वरो महासेनः कार्तिकेयोग्निनन्दनः स्कन्दः कुमारसेनानी स्वामी शङ्करसम्भवः गाङ्गेयस्ताम्रश्चूडश्च ब्रह्मचारी शिखिध्वजः तारकारी उमापुत्रः क्रौञ्चकारिश्च षडाननः शब्दब्रह्मसमुद्रश्च सिद्धः सारस्वतो गुहा सनत्कुमारो भगवान् भोगमोक्षफलप्रदः शरजन्मागणाधीश पूर्वजो मुक्तिमार्गकृत सर्वागमप्रणेता च वाञ्छितार्थप्रदर्शनः अष्टाविंशतिनामानि मदीयानिति यः पठेत् प्रत्युशेषदयायुक्तो मूको वाचस्पतिर्भवे महामन्त्रमायनीति मम नामानुकीर्तनं महाप्राज्ञम् अवाप्नोति नात्र कार्याविचारणा इति श्रीरुद्रयामले प्रज्ञविवर्धनाख्यं श्रीमत्कार्तिकेयस्तोत्रं सम्पूर्णम् ಯದಕ್ಷರ ಪದ ಭ್ರಷ್ಟಾಹೀನಂಚದ್ಭವೆತ್ ತರ್ವ ಕ್ಷಮ್ಯ ತಾಂದೇವ ಕಾರ್ತಿಕೇಯ ನಮೋಸ್ತು ತೇ ಸದ್ಗುರು ಚರಣಾರವಿಂದಾರ್ಪಣಮಸ್ತು ಈ ಶ್ಲೋಕ ನಿಮಗೆಲ್ಲ ಇಷ್ಟ ಆದಲ್ಲಿ ಲೈಕ್ ಮಾಡಿ ಮತ್ತೆ ಈ ಚಾನೆಲ್ನ ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡೋದನ್ನು ಮರಿಬೇಡಿ ಎಲ್ಲರಿಗೂ ಧನ್ಯವಾದಗಳು